कर्तुराज्ञया प्राप्यते फलम्। कर्म किं परम् कर्म तज्जडम्। श्रुतिमहोदधौ पतनकारणम्। फलमशाश्वतम् गतिनिरोधकम्। ईश्वरार्पितम् नेच्छया कृतम्। चित्तशोधकम् मुक्तिसाधकम्। कायवाङ्मनः कार्यमुत्तमम्। पूजनं जपश्चिन्तनं क्रमात्। जगत ईषधियुक्तसेवनम्। अष्टमूर्तिभृद्देवपूजनम्। उत्तमस्तवादुच्चमन्दतः चित्तजं जपध्यानमुत्तमम्। अज्यधारया स्रोतसा समम्। सरलचिन्तनम् विरलतः परम्। भेदभावनात् सोऽहमित्यसौ। भावनाभिदा पावनीमता। भावशून्य सद्भावसुस्थितिः। भावनाबलाद् भक्तिरुत्तमा। हृत्स्थले मनः स्वस्थता क्रिया। भक्तियोगबोधाश्च निश्चितम्। वायुरोधनालीयते मनः। जालपक्षिवद्रोधसाधनम्। चित्तवायवश्चित्क्रियायुताः। शाखयोर्द्वयी शक्तिमूलका। लयविनाशने उभयरोधने। लयगतं पुनर्भवति नोमृतम्। प्राणबन्धनालीनमानसम्। एकचिन्तनान्नाशमेत्यदः। नष्टमानसोत्कृष्टयोगिनः। कृत्यमस्ति किं स्वस्थितिं यतः। दृश्यवारितं चित्तमात्मनः। चित्त्वदर्शनं तत्त्वदर्शनम्। मानसं तु किं मार्गणे कृते। नैव मानसं मार्ग आर्जवात्। वृत्तयस्त्वहं वृत्तिमाश्रिताः। वृत्तयो मनो विद्यहं मनः। अहमयं कुतो भवति चिन्वतः। ऐपतत्यहं निजविचारणम्। अहमिनाशभाज्यहमहन्तया। स्फुरति हृत्स्वयं परमपूर्णसत्। इदमहं पदाभिक्यमन्वहम्। अहमिलीनके प्यलयसत्तया। विग्रहेन्द्रिय प्राणधीतमः। नाहमेक स तज्जडं ह्यसत्। सत्त्वभासिका चित्क्ववेतरा। सत्तया हि चित्तया ह्यहम्। ईशजीवयोर्वेषधीभिदा। सत्स्वभावतो वस्तु केवलम्। वेषहनतः स्वात्मदर्शनम्। ईशदर्शनम् स्वात्मरूपतः। आत्मसंस्थितिः स्वात्मदर्शनम्। आत्मनिर्द्वयादात्मनिष्ठता। ज्ञानवर्जिता अज्ञानहीन चेत्। ज्ञानमस्ति किं ज्ञातुमन्तरम्। किं स्वरूपमेत्यात्मदर्शने। अव्ययया भवा आपूर्णचित्सुखम्। बन्धमुक्त्यतीतं परं सुखम्। विन्दतीह जीवस्तु दैविकः। अहमपेतकं निजविभानकम्। महदिदं तपो रमणवागियम्। कर्तुराज्ञया प्राप्यते फलम्। कर्म किं परम् कर्म तज्जडम्। श्रुतिमहोदधौ पतनकारणम्। फलमशाश्वतम् गतिनिरोधकम्।
ईश्वरार्पितं नेच्छया कृतं चित्तशोधकं मुक्तिसाधकं कायवाङ्मनः कार्यमुत्तमं पूजनं जपश्चिन्तनं क्रमात् जगत ईषधियुक्तसेवनम् अष्टमूर्तिभृद्देवपूजनम् उत्तमस्तवादुच्चमन्दतः चित्तजं जपध्यानमुत्तमम् अज्यधारया स्रोतसा समम् सरलचिन्तनं विरलतः परम् भेदभावनात् सोऽहमित्यसौ भावनाभिदा पावनीमता भावशून्यसद्भावसुस्थितिः भावनाबलाद्भक्तिरुत्तमा हृत्स्थले मनः स्वस्थता क्रिया भक्तियोगबोधाश्च निश्चितम् वायुरोधना लीयते मनः जालपक्षिवद्रोधसाधनम् चित्तवायवश्चित्क्रियायुताः शाखयोर्द्वयी शक्तिमूलका लयविनाशने उभयरोधने लयगतं पुनर्भवति नोऽमृतम् प्राणबन्धनालीनमानसम् एकचिन्तनान्नाशमेत्यदः नष्टमानसोत्कृष्टयोगिनः कृत्यमस्ति किं स्वस्थितिं यतः दृश्यवारितं चित्तमात्मनः चित्त्वदर्शनं तत्त्वदर्शनं मानसं तु किं मार्गणे कृते नैव मानसं मार्ग आर्जवात् वृत्तयस्त्वहं वृत्तिमाश्रिताः वृत्तयो मनो विद्यहं मनः अहमयं कुतो भवति चिन्वतः ऐपतत्यहं निजविचारणम् अहमिनाशभाज्यहमहन्तया स्फुरति हृत्स्वयं परमपूर्णसत् इदमहं पदाभिज्ञमन्वहम् अहमिलीनके प्यलयसत्तया विग्रहेन्द्रिय प्राणधीतमः नाहमेकस तज्जडं ह्यसत् सत्त्वभासिका चित्त्ववेतरा सत्तया हि चित्तया ह्यहम् ईषजीवयोर्वेषधीभिदा सत्स्वभावतो वस्तु केवलम् वेषहनतः स्वात्मदर्शनम् ईशदर्शनम् स्वात्मरूपतः आत्मसंस्थितिः स्वात्मदर्शनम् आत्मनिर्द्वयादात्मनिष्ठता ज्ञानवर्जिता अज्ञानहीन चेत् ज्ञानमस्ति किं ज्ञातुमन्तरम् किं स्वरूपमेत्यात्मदर्शने अव्ययाः भवा आपूर्णचित्सुखम् बन्धमुक्त्यतीतं परं सुखम् विन्दतीह जीवस्तु दैविकः अहमपेतकं निजविभानकं महदिदं तपो रमणवागियम्